दशकं 57 प्रलम्बासुरवधम्। रामसगक्वाभिदिने कामद भगवन् गदो भवान् विपिनं सूनुभिरपि गोपानां धेनुभिरपि संवृतो लसद्वेषः सन्दर्शयन् बलाय स्वैरं वृन्दावनश्रियं विमलां काण्डीरैः सह बालैः भाण्डीरगमागमो वडं क्रीडन् तावत्तावगनिधन स्पृहयालुः गोपमूर्तिरदयालुः दैत्यप्रलम्बनामा प्रलम्बबाहुं भवन्तमापेदे जानन्नप्यविजानन्निव तेन समं निबद्धसौहार्दः वडनिकटे पटुपशुप व्याबद्धं द्वन्द्वयुद्धमारब्धाः गोपान् विभज्य तन्वन् सङ्घं बलभद्रगं भवत्कमपि त्वद्बलभीरुं दैत्यं त्वद्बलगदमन्वमन्यथा भगवन् कल्पितविजेतृवहने समरे परयोधगं स्वदयिततरं श्रीरामानमदत्ताः पराजितो भक्तदासदां प्रथयन् एवं बहुषु विभूमन् बालेषु वहत्सु वह्यमानेषु रामविजितप्रलम्बो जहारतं दूरतो भवद्भीत्या त्वद्दूरं गमयन्तं तं दृष्ट्वा हलिनि विहितगरिमभरे दैत्यस्वरूपमागात् यद्रूपात् सहि बलो विचकितोऽभूत् उच्चतया दैत्यतनोः त्वन्मुखमालोक्य दूरतो रामः विगतभयो दृढमुष्ट्या भृशदुष्टं सपदि पिष्टवानेनं हत्वा दानववीरं प्राप्तं बलमालिलिङ्गितप्रेम्णा तावन्मिलयोर्युवयोः शिरसि कृता पुष्पवृष्टिरमरगणैः आलम्बो भुवनानां प्रालम्बं निधनमेव मार्जयन् कालं विहाय सद्यो लोलम्बरुचे हरे हरे क्लेशान् गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण अखिलगुरो भगवन् नमस्ते।